श्री दत्तात्रेयस्तोत्रम् श्री गणेशाय नमः श्री सरस्वत्यै नमः श्री गुरुभ्यो नमः ओम अस्य श्री दत्तात्रेयस्तोत्रमन्त्रस्य नारद ऋषेः दत्तात्रेयो देवता अनुष्टुप छंदः सकल कामना सिद्ध्यर्थे जपे विनियोगः नारद उवाच अत्रे पुत्रो महातेजा दत्तात्रेयो महामुनेः तस्य स्मरणमात्रेण सर्वपापैः प्रमुच्यते मूर्णनं कौपिनं भस्मं योगपट्टं च धारयन् शैले शृङ्गे तथा मुद्रा दण्डपात्रादिनासनं कंथादूपं च आधारे कर्णमालां च पादुकां कर्णकुण्डलधारे च सिद्धो हे भ्रमते महिं दत्तात्रेयो महादेवो विष्णुरूपो महेश्वरा स्मरणात् सर्वपापानि नश्यन्ते नात्र संशयः माता पूरनिवासे च देवो दत्तात्रेयो मुनेः नित्यं स्नानं प्रकुरुते भागीरथ्यं दिने दिने दत्तात्रेयो हरिः साक्षात् वसन्ते शय्य पर्वते भक्तानां वरदो नित्यं सदेवश्चिन्तितं मया नागहाराधरो देवो मुकुटादेशमन्विता पुष्पमालाधरो देवो सहदेवो वरदो मम अत्रिजो देवदेवेषु मातुर्लिङ्गधर प्रभो सर्वसौभाग्ययुक्तश्च भक्तानां वरदः सदा इति श्रीनारदोक्तं श्रीदत्तात्रेयस्तोत्रं सम्पूर्णम्।